नमस्कार, लोकपथेष्टमा स्वागत छ। पुरुषोत्तम मास महात्म्य पाठ पारायण गरिरहेका छौँ। भनौँ मलमासको महिना चलिरहेको छ। आज 28औं दिन हामी 28औं अध्याय पाठ गर्नेछौँ। आउनु सुरुवात गरौँ। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अथ अज्ञातभूत व्रतफलप्राप्त्याख्यो अष्टाविंशोऽध्यायः। श्रीनारायण उवाच तन्निशम्य भटानाः चित्रगुप्तश्चिरं वृषं पूर्वं लोभाभिभूतोऽयं पश्चाच्चौर्यमचीकरत्। अतः प्रेतत्वमासाद्य पश्चाद्भवतु वानरः ततश्चाहं प्रदास्यामि बौहीं नरकयातनाम्। अयमेव क्रमः श्रेयान् धर्मराजगृहे भटाः इत्येवं चित्रगुप्तेन समादिष्टा विभीषणाः। तथा चक्रुर्भटा शीघ्रं ताडयन्तः शतं द्विजं प्रेतत्वं प्रापितः पूर्वं कानने विफले द्विजः। निर्जले बहुकालं च प्रेतयोनिमवाप्य सः क्षुत्रुभ्यां व्याकुलोऽत्यन्तं बभ्राम गहने वने। प्रेतयोनिगतं दुःखम् अनुभूय ततः परं फलचौर्यसमुद्भूतां कपियोनिमजीगमत्। दिव्ये कालञ्जरे शैले जम्बूखण्ड मनोहरे सुशीतलजलच्छाये फूल यो लाइन फेरि सुशीतलजलच्छाये फलपुष्पसमन्विते तत्रासीत् देवराजेन निर्मितं कुण्डमुत्तमं सरोवरसमं पुण्यं सत्सेव्यं पापनाशकं मृगतीर्थमिति ख्यातं सुराणां विदुर्लभं यस्मिन् कृतेन श्राद्धेन पितरो यान्ति सद्गतिं। यत्र दैत्यभयाद्देवा मृगा भूत्वा निरन्तरम् अभिसस्नुर्निरातङ्का मृगतीर्थमतो विदुः। तत्रायं प्रथमं जन्म कापेयं लब्धवान् द्विजः फलचौर्यकृतात् पापात् आसाद्य मानुषीं तनुं नारदोवाच त्रैलोक्यपावने रम्ये मृगतीर्थे कथं कपिः आवासमकरोद्दुष्टः पापकोटिसमन्वितः। छिन्दि मे संशयं नाथ तपोधनमनोद्गतं भवादृशां न गोप्यं हि स्वशिष्येषु कदाचन। श्रुत उवाच एवं सन्नोदितो विप्रा नारदेन तपोनिधिः उवाच परमप्रीतः सत्कुर्वन् नारदं मुनिं। श्रीनारायण उवाच कश्चिद् वैश्यो महानासीन्नाम्ना वै चित्रकुण्डलः तत्पत्नी तारका नाम्नी पातिव्रत्यपरायणा। तौ उभौ चक्रतुर्भक्त्या पुण्यं श्रीपुरुषोत्तमं तयोः कृतवतोर्मासो गतः श्रीपुरुषोत्तमः। चरमे हनि सम्प्राप्ते उद्यापनमथा करुत्सपत्नीको मुदा युक्तः श्रद्धया चित्रकुण्डलः। द्विजाना कारयामास वेदाङ्गपारगान् उद्यापन विधिं कर्तुं सपत्नीकान् गुणान्वितान्। कदर्योप्यगमत् तत्र धनलोभेन नारद उद्यापनविधौ पूर्णे सञ्जाते चित्रकुण्डलः। अत्युग्रदानैस्तान् विप्रान् सपत्नीकान् अतोषयत् तुष्टेषु तेषु सर्वेषु भूयसीं दक्षिणामदात्। तद्दत्त भूयसी तुष्टा अन्ये विप्रा गृहानयुः अतिलुब्धः कदर्यस्तु रुदंस्तस्थौ तदग्रतः। विनयावनतो भूत्वा सगद्गदमुवाचः चित्रकुण्डलवैश्येष भगवद्भक्तिवासुर पुरुषोत्तमव्रतं सम्यक् भवता विधिना कृतं न तथा न कृतं केन कुत्रापि पृथिवीतले। भवानद्य कृतार्थोऽसि भाग्यवान् असि सर्वथा यत्त्वया परया भक्त्या सेवितः पुरुषोत्तमः। धन्यस्तव पिता धन्या माता च पतिदेवता याभ्याम् उत्पादितः पुत्रस्त्वादृशो हरिवल्लभः। धन्यो धन्यतरश्चायं मासः श्रीपुरुषोत्तमः यत्सेवनादवाप्नोति हैहिकामुस्मिकं फलं दृष्ट्वा हि तावकीं पूजां चकितोऽहं विशाम्पते। अहो त्वया महत्कर्म कृतमे तन्न संशय अन्येभ्यो ब्राह्मणेभ्यश्च धनं दत्त्वा बृहन्मुदा न ददासि कथं मह्यं भाग्यहीनाय भूरिदा इति विज्ञापितस्तेन तस्मै धनमदाद् असौ। तद्गृहीत्वा कर्दु विप्रो धनं भूमिगतं मुदा तत्रानेन महापूजा दृष्टा श्रीपौरुषोत्तमी। पुरुषोत्तममासश्च धनलोभेन संस्तुतः पूजा दर्शन माहात्म्यात् पुरुषोत्तम संस्तवात्। धनलोभकृताद्वापि मृगतीर्थमुपागतः। सूत उवाच दर्शनात् स्तवनाद् वापि धनलोभकृतादपि दुष्टशाखा मृगस्यापि जातं सत्तीर्थसेवनं। किं पुनः श्रद्धया कर्तुर्दर्शनस्तवने द्विजाः पुरुषोत्तमदेवस्य सपत्नीकस्य सादरं। नारद उवाच सुशीतलजले ब्रह्मणस्निग्धच्छाये मनोहरे सद्वृक्षमण्डिते रण्डे तत्स्थितेः कारणं वद। श्रीनारायण उवाच शृणु नारद वक्ष्यामि तुभ्यं शुश्रूषवे नघ अत्रास्ति कारणं किंचित् श्रवणात् पापनाशनं। यदा दासरथी रामः सर्वार्थफलदायकः
हतवान् रावणं दुष्टं बद्ध्वा सेतुं महोदधौ विभीषणादृते तेन राक्षसानावशेषिताः ततो बन्निविशुद्धा सा जानकी स्वीकृताधुना चतुर्मुखमहेशान पुरन्दरपुरःसरैः दशवक्त्रवधप्रीतैर्हे राम त्वं वरं शृणु इत्युक्त्वेऽवीवदद्रामो भक्तानां भयङ्करः सुराः शृणुतमद्वाक्यं यदि देयो वराधुना अत्र एवानरासुरा रक्षोभिर्निर्हताः स ये सञ्जीवयत तान् आसु सुधावृष्ट्या ममाज्ञया तथित्युक्त्वा सुधावृष्ट्या वानरान् समजीवयन् चतुर्मुखमहेशान पुरन्दरपुरःसराः तथा सञ्जीविता सर्वे वानरा जयशालिनः अडूढौकन् रामभद्रं चिरं सुप्तोत्थिता इव तथ पुष्पकमारुह्य वानरात् सर्वतः स्थितान् अजीगदत् सपत्नीकः प्रसन्न मुखपङ्कजः श्रीराम उवाच हे सुग्रीव हनुमन्तौ हे तारात्मजजाम्बवान् मित्रकार्यं कृतं सर्वं भवद्भिः सह वानरैः आज्ञापयन्तु तान् सर्वान् भवन्तो वानरानितः भवद् आज्ञापिता सर्वे यथेष्टं यान्तु ते यतः यत्र यत्र वने ये ते मामका दीर्घजीविनः वसन्ति वानरास्तत्र वृक्षा पुष्पफलान्विताः नद्यो मृष्टजलावाथ शीतलं सुभगं सरा न केऽपि वर्धर्थयिष्यन्ति सर्वे यान्तु ममाज्ञया अतो रामप्रभावेण यतो वानरजातयः तत्र नद्यो मृष्टजलाः सरश्च सुभगं वने लसत्फला महावृक्षा पुष्पपल्लवसंयुताः परन्तु सुखदुःखानि प्राक्तना दृष्टजानि च यत्र यत्र वसिज्जन्तुस्तत्र तत्रोपयान्ति न भुक्तं क्षीयते कर्म इति वेदानुशासनं श्रीनारायण उवाच अथासौ वानरस्तत्र ववृधे पर्वतोपमः बृहत् क्षुत्रिट समायुक्तो लोलुपो व्यसरद्वने जन्मतस्तस्य वक्त्रे भूत्पीडा पित्तसमुद्भवा या सृक्षवते वक्त्र व्रणतः दिवानिशम् अत्यन्तवेदनाविष्टो नात्तुं शक्तस्तु किञ्चन सदा वानरचापल्याद्रुमेभ्यः सत्फलानि च लुनीयपदनाभ्यासे नीत्वा तत्याजभूरिशः नैकत्र पीडया स्थातुं शक्तोऽसौ वानरः क्वचित् वृक्षाद् वृक्षान्तरं गच्छन् मेने मृत्युं सुखावहं कदाचिदपतद्भूमौ बिललापाति दुःखितः अरुरुदद्भग्नगात्रो नीरभ्रष्टो यथा जसः अथौ क्षुत्रिट समाविष्ट श्लथदेहो गलन्मुखः पेतुर्दन्तास्तथा सर्वे व्रणरोगेण पीडिताः पूर्वजन्मकृतात् पापादेवं दुःखमजीगमत् एवं प्रवर्तमानस्य निराहारस्य नित्यशः दैवयोगात् समागच्छन् मासः श्रीपुरुषोत्तमः तस्मिन्नपि तथैवास्ति शीतवातादिपीडितः कदाचित् बाहुले पक्षे विचरन् गहने वने त्रिशितः कुण्डनिकटे न शक्नोत् पातुममृतम् क्षुधाभिष्टोऽपि चापल्या तत्रोच्चैर्वृक्षमारुहत् वृक्षाद् वृक्षान्तरं गच्छन् मध्ये कुण्डमपि पतत् सचिराय निराहार शिथिलेन्द्रियजर्जरः निर्बलः शिथिलप्राणः कुण्डपान्तमुपाश्रितः एवं दिनानि चत्वारि दशमी दिनतः कपे गतानि लुण्ठतः कुण्डे मासे श्रीपुरुषोत्तमे पंचमे दिवसे प्राप्ते मध्यन्दिनगते रवौ व्यसोपपात तत्तीर्थे तोयक्लिन्न वपुः कपे शतं देहं समुत्सृज्य विनिर्धूतमलाशयः सद्यो दिव्य वपुः प्राप दिव्याभरणभूषितम् इन्दीवरदलश्यामं कोटिकन्दर्पसुन्दरं स्फुरद्रत्नकिरीटं च सुचारुजसकुण्डलं लसत्पीतपटं पुण्यं सद्रत्नकटिमेखलं लसत्केयूरबलयं मुद्रिकाहारशोभितं नीलकुञ्चित सुस्निग्ध चिकुरावृतसन्मुखं तदानीम् आगमच्छिद्रं विमानं वैष्णवाश्रितं भेरे मृदङ्गपटः वेणुवीणा बृहत्स्वनं नृत्यदेवाङ्गनं दिव्यं गायद्गन्धर्वकिन्नरं तन्निरीक्ष्य महाभागो दिव्यदेहधरः कपि विस्मयं परमं यातो महापापस्य मे कुतः एतत्पुण्यतमस्यैवं योग्यं वैमानिकं सुखम् अथ काचित् तदुपरि ददारच्छत्रमिन्दुभं चक्रतुश्चामरे तस्य कश्चिद् अप्सरसो मुदा काचित् ताम्बूलहस्ताश्च काचित् नृत्यरताप्सराः काचित् भृङ्गारकं हैमं स्वर्धुनीवारिसंवृतं हस्ते कृत्वा पुरस्तस्थौ गीतवाद्यादि तत्पराः एवं वैभवमालोक्य चित्रन्यस्तैवाभवत् किमेतत् केन पुण्डेन मम पुण्यस्य दुर्मतेः नास्ति मे सुकृतं किञ्चिद् येन यामि हरे पदं श्रीनारायण उवाच इत्थं तर्कयतो बृहत् सुखनिधिं दिव्यं विमानं पुरो दृष्ट्वा विस्मितचेतसो हरिभटौ ज्ञात्वास्य हार्दं परं बद्ध्वाग्रे करसम्पुटं सविनयं नत्वा तदीयं पदम्
वाक्यं सुन्दरमुचतुः कपिजनुस्त्यक्त्वा पुरः संस्थितं श्रीबृहन्नारदीय पुराणे श्रीपुरुषोत्तममास महात्म्ये श्रीनारायण नारद संवादे कदर्योपाख्याने कपिजन्मनि विमानागमनं नाम अष्टाविंशोऽध्यायः। सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। ओम शांति शांति शांति।